बालमोदिनी बलाबलपरीक्षा पुष्पहासाचार्य त्रिपाठी शहडोल। कदाचित् कश्चन सिंहः सिंह्या सह गच्छन् आसीत्। मार्गे कश्चन वृषभः दृष्टः। आहाराय तं संहर्तुम् इच्छन् सिंहः सिंहीम् अपृच्छत्, भद्रे, मम नेत्रयोः रक्तिमा किं दृश्यते इति। आम् इति अवदत् सिंही। मम दंष्ट्रा श्मश्रु च किं शोभेते इति पुनः अपृच्छत् सिंहः। नितरां शोभते उभयम् अपि, सिंही अवदत्। मम पुच्छं किं वर्तुलाकारं जातम्? सिंहः पुनः अपृच्छत्। आम्, पुच्छं वर्तुलम् अस्ति, सिंही उक्तवती। इदानीं दृश्यतां मम कौशलम् इति वदन् सिंहः हठात् आक्रम्य वृषभस्य कण्ठं त्रोटयित्वा तदीयं मांसम् अखादत्। इतः अनतिदूरे एव शृगाल्या सह स्थितः कश्चन शृगालः एतत् सम्भाषणं श्रुत्वा प्रवृत्तम् अपश्यत्। सः अचिन्तयत्, मया अपि एतादृशं शौर्यं दर्शनीयम् इति। किञ्चित् अग्रे यदा गतं तदा कश्चन वृषभः तेनापि दृष्टः। सः शृगालीम् अपृच्छत्, किं मम नेत्रयोः रक्तवर्णता दृश्यते इति। शृगाली शृगालस्य मुखं वीक्ष्य अवदत्, किञ्चिदपि न दृश्यते इति। क्रुद्धः शृगालः तां बहुधा तर्जयित्वा पुनः अपृच्छत्, किं मम नेत्रयोः रक्तता दृश्यते इति। आम् आम् इति भीत्या एव अवदत् शृगाली। किं मम दंष्ट्रा श्मश्रु च शोभेते? पुनः अपृच्छत् शृगालः। भवतः मुखे श्मश्रु एव नास्ति, दन्ताः अपि न दंष्ट्रायन्ते इति अवदत् शृगाली। किन्तु शृगालः तां यदा सक्रोधम् अतर्जयत् तदा शृगाली श्मश्रु दंष्ट्रयोः शोभावहत्वम् अङ्गीकृतवती। किं मम पुच्छं वर्तुलाकारम् अस्ति इति यदा शृगालः अपृच्छत् तदा शृगाली झटिति अवदत् आम् इति, यतः सा पुनः पुनः तर्जनं श्रोतुं न इच्छति स्म। ततः शृगालः वृषभम् आक्रान्तुम् उद्यतः। एतत् लक्षितवान् वृषभः तं पादेन बलात् प्रहृत्य शृङ्गाभ्यां नितराम् अपीडयत्। वृषभेन दूरे क्षिप्तः शृगालः कष्टेन एव उदतिष्ठत्। तस्य दन्ताः मुखात् बहिः आगताः आसन्। शृगाली मन्दं तस्य समीपं गत्वा अवदत्, इदानीं भवतः नेत्रयोः रक्तता दृश्यते, दन्ताः अपि शोभन्ते, पुच्छं च वक्रं जातम् अस्ति, किन्तु सिंहस्य भवतः च भेदः नाम सिंहेन पराक्रमः दर्शितः, भवता च पराजयः प्राप्तः इति।